ॐ श्री गणेशाय नमः। अथ श्री लक्ष्मी कुबेर स्तोत्रम्। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवम्। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः। कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे। दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम्। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा। तयोः कृपया लोकेषु धनसम्पद प्रवर्धते। एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ। दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवम्। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः। कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे। दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम्। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा। तयोः कृपया लोकेषु धनसम्पद प्रवर्धते। एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ। दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवम्। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः। कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे। दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम्। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा। तयोः कृपया लोकेषु धनसम्पद प्रवर्धते। एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ। दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं
लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मी कुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मी कुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मी कुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय
लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम् तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मी कुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम् तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मी कुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम् तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मी कुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मी कुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम् लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम् तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम् कुबेरो यक्षराजश्च
लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः। कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातःकाले नमाम्यहं। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः। कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातःकाले नमाम्यहं। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः। कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातःकाले नमाम्यहं। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ
नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृतेश्चिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवम्। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे। दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम्। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद्प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृतेश्चिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवम्। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे। दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम्। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद्प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृतेश्चिता नित्यं सौख्यं सम्पत्समन्वितम्। अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवम्। लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्म्यै च चपले शुभे। दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतम्। लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहम्। तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभम्। कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद्प्रवर्धते। एतत् स्तोत्रं पठेद् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्ध्यै। ॐ नमः श्रीं ह्रीं क्लीं श्री सिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृतेश्चिता नित्यं सौख्यं सम्पत्समन्वितम्।
अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतं लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभं कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद प्रवर्धते एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतं लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभं कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद प्रवर्धते एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतं लक्ष्मीं कुबेरगृहे नित्यं प्रातः काले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभं कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद प्रवर्धते एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये। ॐ नमः श्रीं ह्रीं क्लीं श्रीसिद्धलक्ष्म्यै नमः। ॐ यक्षाय कुबेराय वैश्रवणाय धनाध्यक्षाय नमः। यः पूजयेत् देवेशीं लक्ष्मीं कुबेरसंयुतां तस्य कृते स्थिता नित्यं सौख्यं सम्पत्समन्वितम् अलक्ष्मीर्नश्यति नृणां धनं सम्पद्यते ध्रुवं लक्ष्मीकुबेरयोः पूजां यः करोति सदा नरः कुबेराय धनाध्यक्षाय लक्ष्मी च चपले शुभे दारिद्र्यं नाशमायातु सर्वान् कामान् प्रयच्छतं
लक्ष्मीं कुबेरगृहे नित्यं प्रातःकाले नमाम्यहं तयोः कृपया तुष्ट्या च भूयात् सर्वमलं शुभं कुबेरो यक्षराजश्च लक्ष्मीश्च हरिवल्लभा तयोः कृपया लोकेषु धनसम्पद् प्रवर्धते एतत् स्तोत्रं पठेत् भक्त्या लक्ष्मीकुबेरसन्निधौ दारिद्र्यं नाशमायाति सर्वसम्पत्समृद्धये